स्टुना इति तृतीयान्तं पदं, स्टुः इति प्रथमान्तं पदम्। एवम् अस्मिन् सूत्रे त्रीणि पदानि सन्ति। स्तोः इदं स्तु शब्दस्य षष्ठ्येकवचनमस्ति। स्तु शब्दस्य षष्ठ्येकवचनमस्ति। स्तु तत्र सा इत्यस्य सकारः इत्यर्थः, तु इत्यस्य तवर्गः इत्यर्थः। अतः स्तोः इत्यस्य अर्थः सकार तवर्गयोः। षष्ठी द्विवचनं किं स्यात्? सा इत्यस्य अर्थः सकारः, तु इत्यस्य अर्थः तवर्गः। तर्हि स्तोः इत्यस्य अर्थः स्यात् सकार तवर्गयोः। सकार तवर्गयोः। सकारस्य तवर्गस्य च, सकारस्य तवर्गस्य च समासं विधाय यदि प्रयोगं कुर्मः तर्हि सकार तवर्गयोः इति स्तोः इत्यस्य अर्थः। स्टुना इदं इष्टु शब्दस्य तृतीयैकवचनमस्ति। कस्य? स्टु। तत्र स इत्यस्य सकारः इत्यर्थः, चु इत्यस्य जवर्गः इत्यर्थः। तर्हि स्टुना इत्यस्य अर्थः स्यात् सकार चवर्गाभ्याम्। तृतीयद्विवचनं किं स्यात्? सकार चवर्गाभ्याम्। स्टु अस्य अर्थः सकार चवर्गौ। सकार चवर्गौ। तर्हि सकार तवर्गयोः सकार चवर्गाभ्याम् सकार चवर्गौ इत्यर्थः। तेन सूत्रार्थः आगच्छति सकार तवर्गयोः सकार चवर्गाभ्याम् योगे। सकार तवर्गयोः सकार चवर्गाभ्याम् योगे सकार चवर्गौ स्तः इति सूत्रः। सकार तवर्गयोः सकार चवर्गाभ्याम् योगे सकार चवर्गौ स्तः इति सूत्रार्थः। अधुना प्रश्नः भवति सकार चवर्गौ स्तः, किन्तु कस्य स्थाने? इदं तु उक्तं नास्ति। सकार तवर्गयोः यदि सकार चवर्गाभ्यां सह सम्बन्धः भवति तर्हि सकार चवर्गौ भवतः, किन्तु कस्य स्थाने इति प्रश्नः। तर्हि इदमेव सम्बध्यते। सकारस्य स्थाने सकारः, तवर्गस्य स्थाने चवर्गः। तर्हि कस्य स्थाने? तर्हि सकार तवर्गयोः स्थाने सकार चवर्गयोः स्थाने। सकार तवर्गयोः
शकार वर्गाभ्याम योगे सकार वर्गयोः स्थाने सकार वर्गौ स्तः तत्रापि दन्त्यस्य सकारस्य स्थाने तालव्यः शकारः भवति तवर्गस्य स्थाने क्रमेण चवर्गः भवति तकारस्य स्थाने चकारः एवं आद्यस्य स्थाने आद्यः तवर्गस्य प्रथमस्य स्थाने चवर्गस्य प्रथमः तवर्गस्य द्वितीयस्य स्थाने चवर्गस्य द्वितीयः तवर्गस्य तृतीयस्य स्थाने चवर्गस्य तृतीयः दन्त्यस्य सकारस्य स्थाने तालव्यः सकारः और तवर्गस्य स्थाने क्रमेण चवर्गः अतः सूत्रार्थः वक्तुं शक्यते सकार तवर्गयोः सकार चवर्गाभ्यां सहयोगे सकार तवर्गयोः स्थाने सकार चवर्गौ स्तः इति सूत्रार्थः। ठीक है। अस्माभिः इको एनर्जी इति सूत्रं पठितमासीत् तत्र किं पठितमासीत् अचि परे पूर्वस्य इकः स्थाने भवति परस्य इकः स्थाने न भवति एवं तस्य स्थाने भवति पूर्वस्य इकारस्य तथा परम् अस्माभिः उदाहरणस्तम्भोः पूर्वस्य तत्र उदाह परयोः स्तम्भो स्थाने पूर्वसवर्गः भवति तत्र परस्य भवति इको एनर्जी इति सूत्रेण पूर्वस्य इकारस्थाने आदेशः क्रियते उदाहरणस्तम्भो इति सूत्रेण परस्य स्थाने कार्यं क्रियते किन्तु अस्मिन् सूत्रे तथा नास्ति पूर्वं तवर्गः अस्ति परं च वर्गः अस्ति चेदपि पूर्वस्य तवर्गस्य स्थाने च वर्गः भवति पूर्वं च वर्गः अस्ति परं तवर्गः अस्ति चेदपि भवति कारणं न अस्मिन् सूत्रे सप्तमी विभक्ति अस्ति न पंचमी विभक्ति अस्ति यत्र सप्तमी भवति अस्मिन् सूत्रे यत्र सप्तमी विभक्ति भवति तत्र पूर्वस्य स्थाने कार्यं भवति तस्मिन् कृते निर्दिष्टे पूर्वस्य यत्र पंचमी भवति तत्र परस्य स्थाने कार्यं भवति तस्मात् इत्युत्तरस्य किन्तु अस्मिन् सूत्रे न पंचमी अस्ति न वा सप्तमी अस्ति पंचमी विधायकानि बहूनि सूत्राणि पंचमी घटितानि बहूनि सूत्राणि अस्माभिः पठितानि डः से लुट् डात् परस्य सस्य लुडागमः पठितं न वा नश्च नान्तात् परस्य सस्य लुडागमः पूर्व सप्तमी घटितानि अपि बहूनि सूत्राणि पठितानि इको एनर्जी यदामजसि तेजो यवायावः तर्हि अस्माभिः अस्य प्रकरणे कानिचित् सूत्राणि पठितानि यैः केवलं पूर्वस्य स्थाने कार्यं क्रियते कानिचित् सूत्राणि आसन् यैः परस्य स्थाने कार्यं क्रियते पुनः कानिचित् तथा आसन् यैः पूर्वपरयोः स्थाने कार्यं क्रियते आद्गुणः वृद्धिरेचि एन्ते गत्युषु उपसर्गाकृति धातौ एकी पररूपम् एका पदान्तागतिः तर्हि पूर्वस्य स्थाने कार्यविधायकानि सूत्राणि पठितानि परस्य स्थाने कार्यविधायकानि सूत्राणि पठितानि पूर्वपरयोः स्थाने कार्यविधायकानि सूत्राणि पठितानि इदं सूत्रं किमस्ति अत्र पूर्वस्य भवतु इत्यपि नियमः नास्ति परस्य भवतु इत्यपि नियमः नास्ति पूर्वं तवर्गः परं च वर्गः तर्हि पूर्वस्य तवर्गस्य स्थाने च वर्गः भवति पूर्वं च वर्गः परं तवर्गः
तदानीमपि तवर्गस्य स्थाने चवर्गः भवति। तवर्गस्य चवर्गेण सह योगो वा भवतु, तालव्य शकारेण सह वा योगो भवतु, उभयथापि तवर्गस्य स्थाने चवर्गः भवति। एवमपि न चिन्तनीयं यत् तवर्गस्य यदा चवर्गेण साकं योगः तदानीमेव तवर्गस्य स्थाने चवर्गः इत्यपि नियमः नास्ति। तवर्गस्य चवर्गेण सह योगः तदानीमपि तवर्गस्य स्थाने चवर्गः। तवर्गस्य यदि तालव्य सकारेण सह योगः अस्ति तदानीमपि तवर्गस्य स्थाने चवर्गः भवति। ठीक है? किन्तु एकः नियमः अस्ति, दन्त्यस्य स्थाने तालव्य सकारः एव भविष्यति। दन्त्य सकारस्य स्थाने किं भविष्यति? दन्त्यस्य तवर्गस्य सकारस्य स्थाने कदापि चवर्गः न भवति और तवर्गस्य स्थाने चवर्गः एव भविष्यति। तवर्गस्य स्थाने तालव्य सकारः भविष्यति इति नियमः अस्ति। तर्हि सकार तवर्गयोः सकार चवर्गाभ्यां सहयोगे सकार तवर्गयोः स्थाने क्रमेण सकार चवर्गौ स्तः इति सूत्रः। ठीक है? उदाहरणमस्ति रामस्य रामस्येते इति उदाहरणमस्ति। तस्य विच्छेदः रामस्येते। रामस्येते इति संधि विच्छेदः। अयं प्रत्ययः सकारः, अयं तालव्यः सकारः। तर्हि सकारस्य सकारेण सह योगः अस्ति। तर्हि सकारस्य स्थाने किं भविष्यति? तालव्यः सकारः। तेन रामस्येते इति प्रयोगः। पश्यतु अत्र सकारस्य सकारेण सह योगः अस्ति। ठीक है? द्वितीयम् उदाहरणं रामश्चिनोति। किमस्ति? रामश्चिनोति। अत्र पश्यतु, अत्र सकारस्य चवर्गेण सह योगः अस्ति। पूर्वस्मिन् उदाहरणे किम् आसीत्? सकारस्य सकारेण सह योगः आसीत्। अत्र सकारस्य चवर्गेण सह योगः अस्ति। इदमेव सूचयितुं द्वितीयम् उदाहरणं प्रदत्तं। दन्त्य सकारस्य तालव्य सकारेण सह यदा योगः तदानीमपि दन्त्यस्य सकारस्य स्थाने तालव्यः भवति। दन्त्यस्य सकारस्य यदि चवर्गेण सह योगः अस्ति तदानीमपि दन्त्यस्य सकारस्य स्थाने तालव्यः सकारः भवति। ठीक? अतः अत्रापि तालव्यः सकारः भवति। तेन रामश्चिनोति।
तृतीयम् उदाहरणं सच्चित् किमस्ति सच्चित् अस्य सच्चित् इति विच्छेदः अस्ति अयं तवर्गः अस्ति अयं चवर्गः अस्ति अत्र तवर्गस्य चवर्गेण संयोगः अस्ति अतः तवर्गस्य स्थाने किं भविष्यति चवर्गः भविष्यति तकारः तवर्गस्य प्रथमः अस्ति अतः तकारस्य स्थाने किं भविष्यति तवर्गस्य प्रथमः चकारः भविष्यति तेन सच्चित् चतुर्थम उदाहरण सारणिजय किम उदाहरण सारणिजय इति उदाहरणम् अस्य विच्छेदः सारणिजय सारंगी कस्य नाम अस्ति भगवतः विष्णोः नाम अस्ति सारंग नामकः नामकं धनुः तेषाम् अस्ति तथा अर्जुनस्य धनुषः नाम किमस्ति गाण्डीवं तथैव भगवतः विष्णोः धनुषः नाम अस्ति सारंगी सारंगम तदस्ति यस्य पार्श्वे सः सारंगी तस्य संबोधने रूपमस्ति हे सारंगिं त्वं जय तर्हि सारंगिन् इति संबोधने रूपमस्ति तर्हि सारंगी जय अयं तवर्गः अस्ति अयं च चवर्गः अस्ति तर्हि तवर्गस्य चवर्गेण संयोगः भवति तर्हि किं भवति तवर्गस्य स्थाने चवर्गः भवति अत्र पश्यन्तु अयं तवर्गस्य पञ्चमः अस्ति अयं चवर्गस्य तृतीयः अस्ति भवतु नाम किन्तु अस्य स्थाने किं भविष्यति पञ्चमः एव भविष्यति योगः प्रथमेन साकं भवतु द्वितीयेन साकं वा भवतु तृतीयेन साकं वा भवतु इति कश्चित् नियमः किन्तु आदेशे नियमः अस्ति प्रथमस्य स्थाने प्रथमः एव द्वितीयस्य स्थाने द्वितीयः एव तृतीयस्य स्थाने तृतीयः एव चतुर्थस्य स्थाने चतुर्थः पञ्चमस्य स्थाने अतः नकारः तवर्गस्य पञ्चमः अस्ति अतः तस्य स्थाने चवर्गस्य पञ्चमः एव
पश्यन्तु अस्माभिः एकं सूत्रं पठितमासीत्। इको सवर्णे साटल्यस्य ह्रस्वश्च तत्सन्धिप्रकरणे पठितमासीत् न वा? तत्रैव अस्ति ह्रस्वश्च स्थाने तालव्यः सन्ति। ह्रस्वश्च रामस्येते इव अथवा रामश्चिनोति। ह्रस्वस् ह्रस्व शब्दस्य प्रथमैकवचनमस्ति ह्रस्वः। विसर्गात् पूर्वं का स्थितिः भवति? ह्रस्वस्। विसर्गः यदा भवति तदा ह्रस्वः, विसर्गात् पूर्वं ह्रस्वस् च इति अस्ति। विसर्गः अत्र न भवति, कारणं किमस्ति? यदा अवसानं भवति चेत् विसर्गः, अत्र तु अवसानं नास्ति। अतः ह्रस्वश्च इति स्थितिः अस्ति। स्तोष्टुराष्टु इति सूत्रेण अस्य स्थाने तालव्यः भवति। तेन ह्रस्वश्च लिच् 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 इति सूत्रं पठितम् अस्माभिः। तत्रापि लिच् च तकारस्य स्थाने जवर्गः लिच्। अन्तादिवच्च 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 ओमानोश्च एतानि सन्ति। तर्हि एवं पठनकाले यदा वयं संस्कृतं पठामः, सूत्रं वा पठन्तु, काव्यं वा पठन्तु, गीतां वा पठन्तु, तर्हि यदि वयं सन्धिं पठितवन्तः तर्हि तत्र का सन्धिः इति चिन्तनं, सन्धिः का इति अवश्यं कर्तव्यम्। तेन नाम उदाहरणानि भवन्ति, वयं न चिन्तयामः, तर्हि पठित्वापि ज्ञातुं न शक्यते कः सन्धिः। तर्हि यदि वयं तथा चिन्तनं कुर्मः तर्हि तत् पठनमपि भवति, पुनः सन्धिप्रकरणस्यापि अभ्यासः भवति। तेन एवं यदा वयं पठामः चेत् पुनः सन्धौ सन्देहः न भवति, का सन्धिः इति चिन्तनार्थं बहु सन्देहः कर्तव्यः भवति। दृष्ट्वैव ज्ञातुं शक्यते कः सन्धिः। महोदय, सूत्रे तृतीयान्तं पदं यदि तिष्ठति तर्हि तत्र किं कार्यं भवति? तदपि निमित्तं परं भवतु पूर्वं भवतु, तेन सह भवतु, तावदेव सम्बन्धः भवतु, तत् पूर्वं वा भवतु परं वा भवतु। अधुना अपरं सूत्रमस्ति सा। सात् इति सूत्रमस्ति। अस्मिन् सूत्रे एकमेव पदमस्ति सा, तच्च पञ्चमितं पदमस्ति। सात् इत्यस्य सकारात् इत्यर्थः। कः अर्थः? सकारात्। इदं सूत्रं स्तोष्टुनाष्टु इति सूत्रात् परमस्ति। अतः स्तोष्टुनाष्टु इति सूत्रात् केवलं तोः इति षष्ठ्यन्तं पदं वर्तते। किमनुवर्तते? तोः और चुः इति प्रथमान्तं पदं च वर्तते। शात् इति पञ्चम्यन्तं पदं सूत्रे अस्ति, तोः इति षष्ठ्यन्तं पदं वर्तते, चुः
सात् इति पञ्चम्यन्तं पदं सूत्रे अस्ति। स्तोः स्टुनास्तु इति सूत्रात् तोः इति षष्ठ्यन्तं पदम् अनुवर्तते। अपि च चुः इति प्रथमान्तं पदम् अनुवर्तते। न पदान्तात् तोरणाम् इति सूत्रात् न इति अव्ययपदम् अप्यत्र अनुवर्तते। सात् इत्यस्य कोऽर्थः सकारात्। सात् इत्यस्य अर्थः सकारात्। तोः इत्यस्य अर्थः तवर्गस्य। चुः इत्यस्य अर्थः चवर्गः। न इत्यस्य अर्थः न। सात् इति पञ्चमी अस्ति। अतः किम् भविष्यति परस्य। तेन सूत्रार्थः भवति सकारात् परस्य तवर्गस्य स्थाने चवर्गः न भवति। सकारात् परस्य तवर्गस्य स्थाने चवर्गः न। सकारात् परस्य तवर्गस्य स्थाने चवर्गः न भवति। तर्हि इदम् आगतम् यत् सकारात् पूर्वस्य तवर्गस्य स्थाने तु चवर्गः भविष्यति, किन्तु सकारात् परस्य तवर्गस्य स्थाने चवर्गः चवर्गात् पूर्वस्य तवर्गस्य स्थाने अपि चवर्गः भविष्यति, चवर्गात् परस्य तवर्गस्य स्थाने अपि चवर्गः भविष्यति। ठीक है। दो परिस्थितियों में तवर्ग को चवर्ग होता है। जब तवर्ग का चवर्ग के साथ योग हो, चाहे तवर्ग का सकार के साथ योग, तालव्य सकार के साथ, तो तवर्ग को चवर्ग होता है। अभी ये निषेध सूत्र आ गया, इससे ये निश्चय हो गया कि यदि तालव्य सकार के पूर्व में चवर्ग तवर्ग रहेगा, तालव्य सकार के पूर्व में यदि तवर्ग रहेगा तब तो उसको चवर्ग होगा, किंतु तालव्य सकार के बाद में यदि तवर्ग रहेगा तो उसको चवर्ग नहीं होगा। ठीक है। किंतु चवर्ग के पूर्व में तवर्ग है तब भी उसको चवर्ग होगा, चवर्ग के पर में भी यदि तवर्ग है तब भी उसको चवर्ग। तो चवर्ग के साथ कोई समस्या नहीं, लेकिन तालव्य सकार के साथ ध्यान देना है। तालव्य सकारात् पूर्वस्य तवर्गस्य स्थाने चवर्गः भवति, किंतु तालव्य सकारात् परस्य तवर्गस्य स्थाने चवर्गः न भवति इति अनेन सूत्रेण। सकारात् परस्य तवर्गस्य स्थाने चवर्गः न भवति। कृष्णः प्रश्नः
धातुः अस्ति तस्मात् नल् प्रत्ययः भवति। अयं प्रच्छ धातुः अस्ति। प्रश्नः इत्यत्र कः धातुः? प्रच्छ धातुः। सूत्रमस्ति यज याच यत विच्छ रक्ष रक्षो न यज्ञः याच्या यत्नः विष्णः प्रश्नः रक्षण एवं धातवः सन्ति यज तस्मात् नल् प्रत्यये कृते सति यज्ञः इति रूपं भवति। याच याच्या यत यत्नः विच्छ तस्मात् विष्णः प्रच्छ तस्मात् प्रश्नः रक्ष तस्मात् रक्षणः एवं अत्र विच्छ धातुः अस्ति अत्र प्रच्छ धातुः अस्ति किन्तु अत्र विक्षस्य विक्ष प्रच्छ अत्र अयं यः भागः अस्ति तस्य स्थाने एकः सूटागमः अस्ति तत्र सकारस्य स्थितिः अस्माभिः एवं स्थितिः ठीक है। तर्हि अत्र सकारेण सह तवर्गस्य योगः अस्ति न? अयं तालव्यः सकारः अयं तवर्गः अयं तालव्यः सकारः अयं तवर्गः। तर्हि सकारेण सह यदि तवर्गस्य योगः भवति तर्हि तवर्गस्य स्थाने चवर्गः भवति इति स्तो ष्टन ष्टु इति सूत्रं वदति किन्तु शाप् इति सूत्रं वदति सकारात् परस्य तवर्गस्य स्थाने च वर्गः न भवति तस्मात् शाप् इति सूत्रेण निषेधः भवति तस्मात् अत्र तवर्गस्य स्थाने च वर्गः न भवति। एवमेव तिष्ठति तेन विष्णुः अपि च प्रश्नः इति रूपम्। समझ में आया? अधुना स्तो ष्टुना ष्टु इति सूत्रेण यः सन्धिः भवति तस्य नाम अस्ति इष्टुत्व सन्धिः। हलसन्धिः इति नाम तु अस्ति किन्तु इष्टुत्व सन्धिः इति। अधुना अपरं सूत्रमस्ति ष्टुनाष्टु सूत्रमस्ति ष्टुनाष्टु
ष्टुना इति तृतीयान्तं पदं ष्टुः इति प्रथमं स्तोः ष्टुना ष्टुः इति सूत्रात् स्तोः इति षष्ठ्यन्तं पदं अनुवर्तते स्तोः इति षष्ठ्यन्तं पदं तर्हि ष्टुना इति तृतीयान्तं पदं ष्टुः इति प्रथमान्तं पदं स्तोः इति षष्ठ्यन्तं पदम् एवम् अनुवृत्य आहत्य अत्रापि त्रीणि पदानि भवन्ति तर्हि यस्यापि सूत्रस्य पूर्वसूत्रवत् स्थितिः भवति तत्र स्तो इति षष्ठ्यन्तं पदमासीत् तत्रापि स्तो इति षष्ठ्यन्तं पदमस्ति तत्र ष्टुना इति तृतीयान्तं पदं तत्र ष्टुना इति तृतीयान्तं तत्र ष्टुः इति प्रथमान्तं पदं तत्र ष्टुः इति प्रथमं तर्हि पूर्वसूत्रवत् अस्यापि अर्थः भविष्यति स्तोः इत्यस्य अर्थः सकार तवर्गयोः ष्टुना इत्यस्य अर्थः षकार तवर्गाभ्यां तत्र ष्टुना इति आसीत् अतः तस्य अर्थः सकार तवर्गाभ्याम् अत्र ष्टुना अस्ति अतः अस्य अर्थः षकार तवर्गाभ्याम् ष्टुः इत्यस्य अर्थः षकार तवर्गौ ठीक है तेन सूत्रार्थः भवति सकार तवर्गयोः षकार तवर्गाभ्यां योगे सकार तवर्गयोः षकार तवर्गाभ्यां योगे सकार तवर्गौ स्तः ठीक है सकार तवर्गयोः षकार तवर्गाभ्यां योगे षकार तवर्गौ स्तः अत्रापि प्रश्नः भवति कस्य स्थाने तर्हि सकार तवर्गयोः स्तः ठीक है तर्हि सकार तवर्गयोः षकार तवर्गाभ्यां योगे सकार तवर्गयोः स्थाने षकार तवर्गौ स्तः इति सूत्रः तत्रापि दन्त्यस्य सकारस्य स्थाने मूर्धन्यः षकारः तवर्गस्य स्थाने क्रमेण तवर्गः अत्रापि सर्वं पूर्वसूत्रवत् अस्ति पूर्वस्य स्थाने अपि परस्य स्थाने ठीक है पूर्वं तवर्गः तथा तवर्गः अस्ति चेदपि कार्यं पूर्वं तवर्गः परं तवर्गः चेदपि कार्यं पुनः तवर्गस्य तवर्गेण सह योगः भवतु षकारेण सह योगः भवतु तवर्गस्य स्थाने तवर्गः एवं सर्वं
विच्छेदः अयं गत्यः सकारः अयं च मूर्धन्यः षकारः तर्हि सकारस्य षकारेण सह योगः विद्यते तर्हि यदि सकारस्य षकारेण सह योगः भवति तदा सकारस्य स्थाने षकारः भवति तर्हि दन्तस्य स्थाने मूर्धन्यः भविष्यति रामष्टीकते किमस्ति रामष् द्वितीयम् उदाहरणं रामष्टीकते अस्य सन्धिविच्छेदः अस्ति रामष्टीकते रामष्टीकते टीकते इत्यस्य अर्थः मन्यः गच्छति गतौ अस्ति अयं धातुः गच्छति इत्यर्थः रामः गच्छति रामष्टीकते इत्यस्य अर्थः रामः गच्छति तर्हि अयं दत्यः सकारः अयं प्रवर्गः तर्हि सकारस्य प्रवर्गेण सह योगः अस्ति अतः सकारस्य स्थाने किं स्यात् षकारः मूर्धन्यः षकारः ये हमेशा ध्यान रखना कि सकार टवर्ग के साथ योग होगा तो दंत सकार को मूर्धन्य ही होगा टवर्ग होगा ऐसा कभी मत सोचो ठीक है तो अत्रापि मूर्धन्यः भवति तेन रामष्टीकते तेष्टा अस्य सन्धिविच्छेदः अस्ति तेष्टा किमस्ति मूर्धन्यः षकारः अयं च तवर्गः अतः अत्र तवर्गस्य षकारेण सह योगः अस्ति तर्हि तवर्गस्य षकारेण सह योगः भवतु टवर्गेण सह वा योगः भवतु तवर्गस्य स्थाने किं भवति टवर्गः तवर्गस्य षकारेण सह योगः स्यात् टवर्गेण वा योगः स्यात् तदा तवर्गस्य स्थाने टवर्गः भवति अयं टवर्गस्य प्रथमः अतः अस्य स्थाने टवर्गस्य प्रथमः भवति तर्हि तकारस्य स्थाने किं भवति
चूर्ण की। हाँ उसको वो टेस्टी है, चूरनी करके कर देते हैं, या तो धुलो बोलते हैं, धुलो। चीनी चीनी के पेस्टो में चीनी धुलो, चीनी का धूल है वो, वही बोलते हैं ना धूल। जो भी वो आटे की तरह होगा पिसा हुआ वो धुलो हो जाएगा। समानार्थी प्रयोग जैसे चीनी के चूर्ण को क्या बोलते हैं? बूरा। उसको बूरा बोलते हैं, सूरा नहीं, पूरा अथवा बूरा, लेकिन वो चीनी का धूल है। पेस्टा, पेस्टा इसका अर्थ आपकी पुस्तक में लिखा है चूर्णकार। जैसे मुख्य शब्द पेस्ट्री, ऐसा त्रिश प्रत्यांत पेस्ट्री, पेस्टा, पेस्टारो, पेस्टा, उसमें एक वचन है पेस्टा। ठीक है, तट्टिका चतुर्थम उदाहरण तट्टी। अस्य विच्छेदः अस्ति तत् टीका। अयं टवर्गः अस्ति, अयं च टवर्गः अस्ति। अत्र टवर्गस्य टवर्गेण सह योगः अस्ति, तस्मात् टवर्गस्य स्थाने किं भविष्यति? टवर्गः भविष्यति। तर्हि तकारस्य स्थाने टकारः भवति। इसके दो अर्थ कर सकते हैं, तस्य टीका है कि तट्टिका, उसकी टीका, उस ग्रंथ की टीका, अथवा सचासो टीका, वह टीका लो, वो टीका लो, उसकी टीका लो। ताम टीका माने और तस्य टीका माने, दोनों अर्थ में तट्टिका माना है तो कर्मधारय समास भी कर सकते हैं और शक्ति तत्पुरुष भी कर सकते हैं। साचासो टीका इति तट्टिका, उस टीका को वह टीका, और तस्य टीका इति तट्टिका, उसकी तट्टिका। पंचम उदाहरण चक्र ढौकसे। चक्र चक्री इदमपि भगवतः विष्णोः नाम अस्ति। चक्रम तेषाम् अस्ति, अतः तेषां नाम अस्ति चक्री। तस्य संबोधने रूपं भवति चक्रिन्, हे चक्रिन् त्वं ढौकसे। ढौकसे इत्यस्यापि अर्थः गच्छति, गच्छति। नौकरी गतम धातु का एक लगा।
नौकरी गतौ। ठीक है, तर्हि अयं तवर्गः अस्ति, अयं च तवर्गः अस्ति। तवर्गस्य तवर्गेण सह योगः विद्यते, अतः तवर्गस्य स्थाने किं भविष्यति? तवर्गः भविष्यति। नकारः तवर्गस्य पञ्चमः, अतः तस्य स्थाने तवर्गस्य पञ्चमः भवति। तर्हि नकारस्य स्थाने किं भवति? नकारः। ठीक है, समझ में आया? अनेन सूत्रेण यः सन्धिः भवति तस्य नाम इष्टत्व सन्धिः। ठीक है, अधुना अस्य निषेधसूत्रमस्ति। न पदान्तात् टोरणाम्। किं सूत्रं? न पदान्तात् टोरणाम्। चिन्तयन्तु, अस्मिन्नेव सूत्रे इत्युक्तसन्धिः अस्ति। न पदान्तात् टो अनाम्। पदान्तात् टो अस्ति, तवर्गस्य तवर्गेण साकं योगः अस्ति, तस्मात् तकारस्य तकारः सन्ति। न पदान्तात् टो। अस्मिन् सूत्रे न इति अव्ययपदम्, पदान्तात् इति पञ्चमेकं पदम्, टोः इति पञ्चमेकं पदम्, अनाम् अनाम् इति लुप्तषष्ठ्यन्तम्, अनामः इति स्यात्। अनाम् इति लुप्तषष्ठ्यन्तम्। स्तोश्चुराश्चुः इति सूत्रात् स्तोः इति षष्ठ्यन्तं पदं वर्तते। ष्टुनाष्टुः इति सूत्रात् ष्टुः इति प्रथमान्तं पदं वर्तते। न इति अव्ययपदम्, पदान्तात् इति पञ्चमेकं पदम्, टो इति पञ्चमेकं पदम्, अनाम् इति लुप्तषष्ठ्यन्तं पदम्, स्तोः इति षष्ठ्यन्तं पदम्, ष्टुः इति प्रथमान्तम्। अत्र न इत्यस्य अर्थः न पदान्तात् इत्यस्य अर्थः पदान्तात्, टोः इत्यस्य अर्थः तवर्गात्, टोः इत्यस्य अर्थः
नाम भिन्नस्य। ठीक है, स्तोः इत्यस्य अर्थः सकार तवर्गयोः, ष्टुः इत्यस्य अर्थः षकार तवर्गौ। तर्हि सूत्रार्थः भवति पदान्तात् तवर्गात् पञ्चमी अस्ति, अतः परस्य इति आगच्छति। परस्य पदान्तात् तवर्गात् परस्य अनाम इत्यस्य अर्थः नाम भिन्नस्य। नाम भिन्नस्य नाम भिन्नस्य। स्तोः स्थाने ष्टुः न स्यात्। पदान्तात् तवर्गात् परस्य नाम भिन्नस्य नाम के हल कर नाम भिन्नस्य स्तोः स्थाने ष्टुः न स्यात्। नाम संज्ञा वाला नाम नहीं, नाम नामनी नामानी वाला नाम नहीं। राम नाम आम वाला होकर के नाम हो जाता वो वाला, इसलिए उसको महालम। ठीक है, तर्हि पदान्तात् तवर्गात् परस्य नाम भिन्नस्य स्तोः स्थाने ष्टुः न स्यात् इति सूत्रः। पदान्त तवर्ग के बाद यदि सकार हो अथवा तवर्ग हो तो उसको षकार अथवा तवर्ग नहीं होगा। ठीक है, पदांत तवर्ग के बाद यदि दंत सकार आ जाए अथवा तवर्ग आ जाए तो दंत सकार को मूर्धन्य नहीं होगा और तवर्ग को तवर्ग। ष्टुनाष्टु सूत्र में तो एक आता कि नहीं, सकार और तवर्ग का यदि शकार और तवर्ग के साथ योग हो तो सकार को षकार होगा और तवर्ग को तवर्ग होगा। वो पहले आए, पूर्व में आए, पर में आए, ऐसा कोई नियम उसने नहीं किया, लेकिन इस सूत्र ने थोड़ा सा नियंत्रण कर दिया। जैसे ष्टुनाष्टु के ऊपर साप ने नियंत्रण किया कि तालव्य सकार के बाद यदि तवर्ग होगा तो उसको चवर्ग नहीं होगा। उसी तरह इस सूत्र ने नियंत्रण किया यदि पदान्तात् तवर्गात् परः यदि सकारः अथवा तवर्गः अस्ति तर्हि तस्य स्थाने षकारः अथवा तवर्गः न भवति। अपदान्त के होगा तो कोई दिक्कत नहीं, तवर्ग यदि अपदान्त है तो समस्या नहीं है, लेकिन यदि पदांत है तो ठीक है। तवर्ग यदि पदांत है तो आपको ये ध्यान रखना है कि यदि पदांत तवर्ग के बाद तवर्ग आया है
षट् सन्तः। षट् सन्तः इति उदाहरणम्। षट् इदं षट् शब्दस्य प्रथमा बहुवचनमस्ति। षट् षट् षड्भिः षड्भ्यः षड्भ्यः षण्णाम षट्सु। ठीक है, तो षट् इदं पदमस्ति न, सन्तः इदमपि पदमस्ति। सत् शब्दस्य प्रथमा बहुवचनमस्ति। 6 सज्जन हैं। षट् सन्तः सन्ति। ठीक है, तर्हि षट् इति पदमस्ति। पदान्तः कः अस्ति? टकारः। तर्हि अयं पदान्तटवर्गः अस्ति न? अयं सकारः अस्ति। ष्णाष्टुः इति सूत्रं वदति सकारस्य यदि षकारेण सह अथवा टवर्गेण सह योगः भवति तर्हि सकारस्य स्थाने षकारः भवति। उदाहरण पढ़े थे रामषष्ठा। रामस षष्ठा ऐसा था। रामस में दंत सकार था, बाद में मूर्धन था, दंत को मूर्धन हो गया कि नहीं? तो उसी तरह से अत्र सकारस्य टवर्गेण सह योगः अस्ति। रामष्टीकते रामष अत्र सकारस्य टवर्गेण सह योगः अस्ति न, अतः सकारस्य स्थाने षकारः संजातः। अत्रापि सकारस्य टवर्गेण सह योगः अस्ति। तस्मात् ष्टुनाष्टुः इति सूत्रानुसारम् अत्र मूर्धन्यः षकारः प्राप्तः अस्ति। किन्तु इदं सूत्रं वदति पदान्तात् टवर्गात् परस्य सस्य स्थाने मूर्धन्यः षकारः न भवति। पदान्त टवर्ग के बाद यदि दंत सकार आएगा तो उसको मूर्धन्य सकार नहीं होगा। इसीलिए षट् सन्तः। ठीक है, षट् थे षट् यहां पर देखिए पदार्थ टवर्ग के बाद टवर्ग ते षट् सन्ति वो 6 ते षट् सन्ति वो 6 लोग। तर्हि अत्र पदान्तात् टवर्गात् परात् टवर्गः अस्ति न, अत्र ष्टुनाष्टुः इति सूत्रेण टवर्गः प्राप्तः अस्ति, किन्तु अनेन निषेधः। पदान्तात् टवर्गात् परस्य दन्त्यस्य षकारस्य स्थाने मूर्धन्यः षकारः न भवति। पदान्तात् टवर्गात् परस्य टवर्गस्य स्थाने टवर्गः भवति। तर्हि अत्र मूर्धन्यः न भवति, अत्र च टवर्गः न भवति। यथा स्थितिः तिष्ठति तेन षट् सन्तः षट् ते एवं समझ में आया? सूत्रेस्मिन् अनामो इत्युक्ते बता आ रहा उदाहरण। ईटे क्या है?
ईड स्तुतौ धातु अस्ति ईडे ईडे सुने होंगे ना अग्निमीले वो उत्तम पुरुष एकवचन ईडे इत्यस्य अर्थः स्तौति ईड स्तुतौ धातु अस्ति तस्य लट्लकारस्य प्रथम पुरुषस्य एकवचनम् आत्मनेपद क्या है ता आता मुझा ये धंधे तो ईट धातु से ते पड़ते हुआ ईट ते ठीक है अत्र पश्यन्तु अयं तवर्गः अस्ति किंतु पदान्तः नास्ति पद तो ये है ना पूरा तो पदांत तो यहाँ पर ये तवर्ग पदांत तवर्ग तो पद के मध्य में ठीक है हमने क्या कहा है पदांता तवर्गात् परस्य स्तोः स्थाने स्तुः न भवति पदांत तवर्ग के बाद यदि तवर्ग होगा तो उसके स्थान पर नहीं होगा यदि हम सूत्र में से पदांता हटा दें सूत्र में से पदांता हटा दें तो क्या होगा तवर्गात् परस्य स्तोः स्थाने स्तुः न स्यात् तवर्गात् स्तोः स्थाने स्तुः तो यहाँ पर भी तवर्ग से पहले तवर्ग है कि नहीं यहाँ पर भी निषेध हो जाएगा निषेध हो जाएगा तो क्या रूप बनेगा ईट ते क्या रूप बनेगा रूप बनता क्या है ईट ते तो ईट ते यह रूप बने इसके लिए हमने दे दिया है पदांता तो पदांता पदांता जब सूत्र में है तो सूत्रार्थ होता है पदांता तवर्गात् परस्य स्तोः स्थाने स्तुः न स्यात् अत्र तवर्गः पदान्तः नास्ति तस्मात् न पदान्तात् पूर्णम् सूत्रं नागच्छति स्तुः इति सूत्रम् आगच्छति ये तवर्गस्य स्थाने तवर्गः भवति ईटे ठीक है तो ईटे इत्यादि रूपों की सिद्धि के लिए हमने सूत्र में पदांतात् यह शब्द दिया है ठीक है अधुना पृच्छति डो किं सर्वेष्टमं सर्वेष्टमं प्रश्नास्ति सूत्रे टो इति पदं किमर्थं दत्तं टो इति पदं निष्कासयन्तु टो इति पदं अपसारयन्तु सूत्रे टो इति पदं किमर्थं इति प्रश्न कर्तुम् आसीत् सूत्रे टोः इति पदं किमर्थम् यदि सूत्रात् टोः इति पदं निष्कासयामः तर्हि सूत्रं किं स्यात् न पदान्तात् अनाम् न टोः इसको हटा देंगे तो क्या सूत्र बनेगा न पदान्तात् अनाम् पदान्तात् अनाम है तो क्या हो जाएगा ना पदान्तात् अनाम् तो हटा देंगे सूत्र किम से ना पदान्तात् अनाम् सूत्र का अर्थ क्या होगा पदान्तात् परस्य स्तोः पदान्तात् परस्य नाम भिन्नस्य स्तोः स्थाने स्तुः न स्यात् तो रहता होता पदान्तात् तवर्गात् परस्य यदि टो इति न स्यात् तर्हि किं स्यात् पदान्तात् परस्य तो प्रश्न होगा कि भाई पदान्त कौन इतना ही जब कहेंगे पदान्तात्
परस्य नाम भिन्नस्य स्तोः स्थाने ष्टु न स्यात्। तो प्रश्न होगा पदांता कहाँ भवेत्? तो ष्टुनाष्टु से ष्टुना आ जाएगा। क्या आ जाएगा? और उसका हम पंचमी विभक्ति में विपरिणाम कर देंगे। क्या कर देंगे? ये सूत्र की संख्या देखिए, ष्टुनाष्टु की संख्या क्या है? 41। इसका तो उससे ष्टुना आ जाएगा। क्या आ जाएगा? और उसको हम पंचमी में विपरिणाम कर देंगे। तो ष्टुना का पंचमी क्या बनेगा? स्टो। क्या होगा? तब इस सूत्र का अर्थ हो जाएगा पदांतात् ष्टोः परस्य नाम भिन्नस्य स्तोः स्थाने ष्टुः न स्यात्। क्या हो जाएगा? पदांतात् ष्टोः परस्य। जब टो है तो केवल होता है टोः परस्य। अभी हो जाएगा ष्टोः परस्य। पदांतात् ष्टोः परस्य नाम भिन्नस्य स्तोः स्थाने ष्टुः। मतलब पदांत षकार अथवा टवर्ग के बाद, पदांत षकार अथवा टवर्ग के बाद दंत सकार अथवा तवर्ग होगा तो उसके स्थान पर मूर्धन्य सकार और टवर्ग नहीं होगा। ये अर्थ हो गया। टो रहता तो केवल अर्थ होता है टवर्ग के बाद यदि होगा तो नहीं होगा, लेकिन अब ष्टो होगा तो षकार के बाद यदि तवर्ग सकार के बाद भी नहीं होगा और टवर्ग के बाद भी नहीं होगा। तो देखिए एक उदाहरण तो है षट संख्या। एक उदाहरण है सर्पिष्टमम्। किमस्ति? सर्पिष्ट सर्पिष्टमम्। षट् सन्तः सर्पिष्टमम्। देखिए यहाँ पदांत ये भी पद है, ये भी पद है। अत्र पदांतः टवर्गः अस्ति, अत्र पदांतः षकारः। हमारा सूत्र कह रहा है कि पदांत टवर्ग के बाद अथवा पदांत षकार के बाद दंत सकार अथवा टवर्ग होगा तो उसके स्थान पर मूर्धन्य सकार और टवर्ग नहीं होगा। यहाँ पदांत टवर्ग के बाद दंत सकार है, इसलिए यहाँ पर इसको मूर्धन्य नहीं होगा। यहाँ पदांत षकार के बाद तवर्ग है, यहाँ पर भी इसको मूर्धन्य टवर्ग नहीं होगा। ठीक है? तो यहाँ नहीं होगा तो षट संतान रूप बनेगा, यही हमको इष्ट भी है। यहाँ पर नहीं होगा तो रूप बनेगा सर्पिष्टमम्, और सर्पिष्टमम् ये रूप हमको इष्ट नहीं। हमको तो सर्पिष्टमम्। ठीक है? इसलिए इसमें इस सूत्र में टो पद दिया। क्या पद दिया? जब सूत्र में टो रहता है तो ये सूत्र जहां पर टवर्ग पदांत टवर्ग होता है वहीं पर प्रयुक्त होता है। मूर्धन्य सकार से सूत्र का कोई लेना देना, पदांत मूर्धन्य सकार हो मत हो उससे कोई लेना देना। पदांत टवर्ग के बाद यदि मूर्धन्य दंत सकार और टवर्ग होगा तब तो ये सूत्र निषेध करेगा। पदांत मूर्धन्य सकार के बाद यदि टवर्ग आता है तो ये सूत्र निषेध नहीं करेगा, इसलिए यहाँ नहीं लगेगा। निषेध नहीं होगा, सूत्र लगेगा, उससे टवर्ग को टवर्ग हो जाएगा, सर्पिष्टमम्। ठीक है? तो टो क्यों दिया? तो आपको उत्तर देना है कि जहां पर
तबर के बाद यदि दलित सकार और तबर आता है तभी निषेध होता है, अन्यत्र निषेध नहीं। ठीक है, समझ में आया? इस प्रकार को खत्म कर दें। अभी दिया था अनाम, नाम भिन्नस्य, और नाम भिन्नस्य को पढ़ लीजिए। देखिए षट नाम, षट नाम, यहां पर पदार्थ कवर गए, उसके बाद तवर गए, तो यहां पर भी निषेध हो जाएगा। ठीक है, तो क्या बनेगा? षड नाम, रूप क्या बनता है? षड नाम, ऐसा रूप बनाना है। षड नाम, ठीक है, तो दिया पुस्तक। सूत्र तो क्या कहना? पदान्ता टवर्गात् परस्य टवर्गस्य स्थाने टवर्गात् न भवति, अत्र पदान्त टवर्गः अस्ति तस्मात् परं टवर्गः अस्ति, तर्हि तस्य स्थाने टवर्गः न भविष्यति, न भविष्यति इसीलिए सूत्र में दे दिया अनाम। नाम भिन्न स्थान में निषेध होगा, जैसे षट संता, यहाँ तो नाम नहीं है इसलिए यहाँ निषेध हुआ। षट थे, यहाँ पर भी नाम नहीं, यहाँ पर भी निषेध हुआ। षट नाम, यहाँ पर तो नाम ही है इसलिए यहाँ पर निषेध। नाम भिन्न स्थान में निषेध होगा, जहाँ पर नाम है वहां पर निषेध। तस्मात् तत्र निषेधः न भवति, निषेधः न भवति। इति सूत्रेण नकारस्य स्थाने किं भवति? णकारः भवति। तवर्गस्य तवर्गेण साकं योगः, तवर्गेण सह तवर्गस्य योगः अस्ति, अतः तवर्गस्य किं भवति? तवर्गः भवति। नकारः तवर्गस्य पंचमः अस्ति, अतः तस्य स्थाने तवर्गस्य पंचमः भवति। तेन षट् नाम इति भवति। षट् नाम, और उसके बाद जो है आगे एक सूत्र आने वाला है, उस सूत्र से टाको भी नाम आगे आएगा। ये रोल विनाश के विनाश को, उससे टाको भी ना हो जाता है तो षड नाम। अभी देखिए एक प्रयोग होता है शरणवती, शरणवती होता है 96 शरणवती, और एक प्रयोग होता है शरणनगरिया। ठीक है, शरणवती ही और शरणनगरिया। शरणवती इत्यस्य संधि विच्छेदः अस्ति शरणवती। अस्य संधि विच्छेदः अस्ति शरणनगरिया। षट्नवति षट्नगरिया। देखिए यहाँ पर अयं पदान्ता टवर्गः अस्ति, अयं च टवर्गः अस्ति, पदान्ता टवर्गात् परः टवर्गः अस्ति। ठीक है, अत्र ष्टुनाष्टुः इति सूत्रेण नकारस्य स्थाने नकारः प्राप्तः अस्ति, किन्तु न पदान्तात् टोरणाम् इति सूत्रेण निषेधः प्राप्तः अस्ति।
निषेध हो जाएगा तो षण्णवती रूप नहीं बनेगा। नाकोड़ा नहीं होगा तो षण्णवती कैसे होगा? ठीक है, तो वार्तिक बदल दिया। अनाम नवति नगरी नामति, अनाम नवति नगरी नामति। वार्तिक का अर्थ है कि तीन शब्दों को छोड़ के ये सूत्र लगता है। नाम जहां पर होगा वहां पर निषेध नहीं होगा, नवति जहां पर होगा वहां पर भी निषेध नहीं होगा, और नगरी जहां पर होगा वहां पर भी निषेध, तीन स्तर में निषेध नहीं होगा, नाम में, नवति में और नगरी में, तीन स्तरों पर निषेध। तो षण्णाम नाम का उदाहरण हो गया, सट नाम, सट, यहाँ पर नाम है, यहाँ पर नवति है, यहाँ पर तीनों जगह निषेध नहीं होगा। नहीं होगा तो नाश्ते से जो है ना हो जाएगा, और फिर स्टापो भी ना हो जाता है। आगे एक सूत्र आने वाला है, तो नाम, नवति और महोदय तत्र सूत्रे एव अनामिति अस्ति खलु, पुनः वार्तिककाराणां क्योंकि वार्तिक इसलिए क्योंकि सूत्र में तो अनाम था, नवति और नगरी नहीं था, तो वार्तिककार ने कहा कि केवल अनाम मत बोलिए, अनाम नवति नगरी नाम ऐसा बोलिए। ठीक है, यद्यपि सूत्र में अनाम कहा ही था, फिर कहने की जरूरत नहीं थी, तो वार्तिककार उसी को पूरा कर देंगे। अनाम इति मास्तु, अनाम इत्यस्य स्थाने अनाम नवति नगरी नाम इति। तो नाम को छोड़ दीजिए, नवति को छोड़ दीजिए और नगरी को छोड़ दीजिए। ठीक है, एतेषु त्रिषु स्तरेषु निषेधः न भवति। इस प्रकार का एक और सूत्र देते हैं, तो सूत्रमस्ति तो षष्ठं पदम्, श्री सप्तमं पदम्, अत्र ष्टुनाष्टु इत्यतः ष्टुः इति प्रथमान्तं पदं वर्तते, अपि च न पदान्तात् इत्यतः न इति अव्ययः। ठीक है, तो इति षष्ठं पदम् अस्ति, श्री इति सप्तमं पदम् अस्ति, टुः इति प्रथमान्तं पदं वर्तते, न इति अव्ययः। शी इत्यस्य अर्थः षकारे, पंचमी अस्ति अथवा सप्तमी अस्ति अथवा परे आगच्छति। तो इत्यस्य अर्थः तवर्गस्य, टु इत्यस्य अर्थः तवर्गः, न इत्यस्य अर्थः न। षकारे परे तवर्गस्य स्थाने तवर्गः न भवति। षकारे परे तवर्गस्य स्थाने तवर्गः न स्यात्। षकारे परे तवर्गस्य स्थाने तवर्गः न स्यात्। ठीक है, उदाहरण देखिए, सन षष्ठः, सन षष्ठः। देखिए यहाँ पर षकार पर है,
शकारे परे तवर्गस्य स्थाने तवर्गः नहीं होगा संसष्टा। तो दो देखिए स्तो स्त्रा स्तु इति सूत्रस्य निषेध सूत्रम् एकमेव अस्ति सा, परन्तु अस्य निषेधकं सूत्रद्वयमस्ति न पदान्तात् टोर्ना और स्तुनास्तु इसके निषेध करने वाले दो सूत्र न पदान्तात् टोर्ना और तो दो जगह ध्यान देना है। शकारे परे पूर्वस्य तवर्गस्य स्थाने कदापि तवर्गः न भविष्यति। मूर्धन्य शकार यदि बाद में हो तो उससे पहले जो तवर्ग है उसको कभी भी तवर्ग नहीं। एक ध्यान देना। दूसरा पदांत तवर्ग के बाद यदि तवर्गः भवति अथवा सकारः भवति तर्हि तस्य स्थाने तवर्गः अथवा शकारः भवति। ये दो चीज ओम नत्वा सरस्वती
च